ततः शिष्याचार्यतया शिष्याचार्यतया तथैव तथैव पितृपुत्राद्यात्मना पितृपुत्राद्यात्मना भेदतः भेदतः स्वप्ने स्वप्ने जागृते वा य य एष एष पुरुषो पुरुषो माया माया परिभ्रामितः परिभ्रामितः तस्मै तस्मै श्रीगुरुमूर्तये नम गुरुमूर्तये इदं नमः इदं श्रीदक्षिणामूर्तये। श्रीदक्षिणामूर्तये। ये ह्यस्तने क्वचित् अवष्टम्भः आसीत् ईश्वर प्रतिविज्ञायां जी पाकारम्भे रूपम् इव चोदितम्। जी जी ये ईश्वर प्रतिविज्ञायां केनचित् प्राप्तं किम्? न दृष्टं सूचना न मिलितम्। तत्र ध्वनिः समायाति। हाँ आयाति आयाति। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमरुगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। चत्वारिंशत्तमः तु सञ्जातः। जी अंकुरो जायत इति न भवेत् कारगात्मता। असत्वे कारकाणां हि समूहो न भवेत् तदा कर्माख्यस्य ह्यसत्यत्वात् सम्बन्धो असता कथम्। तस्मात् स एव भगवान् स्वयमेव प्रकल्पते तथा तथा भावरूपैः सन्नेव परमेश्वरः। ये अंकुरो जायत इति न भवेत् कारकात्मता कार बीजांकुर न्यायेन कार्यकारण संबंधः नास्ति इत्येव अत्र अभिप्रेतम्। अंकुरो जायते भूमौ इत्यत्राह असतो अंकुरस्य कारणता कर्तृता न स्यात्। असत्ये कारकाणां हि समूहो न भवेत् तदा कर्माख्यस्य ह्यसत्वात् तत्सम्बन्धो असता कथम्। तस्मात् स एव भगवान् स्वयमेव प्रकाशते तथा तथा भावरूपैः सन्नेव परमेश्वरः। एतस्य संक्षिप्य सत्कार्यवादः परमेश्वरस्य एव तत्तद् भावरूपेण प्रकाशनम् इति अनेन स्थापितम्। और अस्य पूर्ववर्ती अंकुरः बीजांकुरादिवत् कार्यकारणभावः नास्ति इति यावतः उपरि क्रियताम्। वृत्तिः सम्यक् न दृश्यते। ततः क्रिया नोत्पद्येत तस्मात् चिद्रूपः परमेश्वरः तथा तथा भावरूपैः स्वयमेव प्रकल्पते भवति। स च नित्यमेव सन्निति कथम् असत्कार्यताशङ्का। इदानीम् अस्य असौ वादी एव परमेश्वरः नित्यः तर्हि नित्यमेव सन् कथम् असत्कार्यता शङ्का। कार्येपि यदि परमेश्वरः यदि नित्यः कार्ये अनित्यत्वं कथं भवति। जगति यत्किमपि वर्तते तत् परमेश्वरसदृशः नित्यं भवितुमर्हति। अग्रे स्वयं च न प्रजायेत केनान्येन प्रजन्यते व्यतिरिक्तेन कर्त्राद्या यदि स्युस्ते तदात्मकाः। स्वयं च असत्वात् घटादिः कथं जायेत जननकर्ता कथं स्यात् यदा तदा केन सामर्थ्येन अन्येनापि कुम्भकारादिना कथमसत् जन्मयोग्यता लक्षणा स्वभावरहितं शशशृङ्गादि विशिष्टं जन्येत।
ये स्वयं न प्रजायते, स्वयं ये घटादिकं स्वयं स्वात्मानं न करोति, घटः स्वयं स्वात्मानं न करोति। जी और तथा कीन सामर्थ्येन कुंभकारादिना निमित्तेन यद्वा उपादानेन कथम असत जन्म योग्यता लक्षण स्वभाव रहितम शृंगात विशिष्टम। यदि जन्म योग्यता लक्षण स्वभाव नास्ति, जी उपादान नास्ति, और निमित्तम अपि नास्ति, तो शशृंगादि विशिष्टम कथम जन्येत, कथमपि अस्य उत्पत्तिः न संभवति इति वादी आशंकते। जनयिता यद्यपि सन् तथापि तत्सत्ताजन्यस्य न काचित् भवति व्यतिरिक्तत्वात् ततस्तस्यापि न तस्य योगिता भक्तिः। जनयिता यद्यपि सन् तथापि तत्सत्ताजन्यस्य न काचित् भवति, यदि एवं स्यात्, यदि असत्वात् स्वयं यदि न जायते और यदि सतः असदुत्पत्तिर्भवति, जनयिता सद्भूतः अपि एवं स्यात्, तथापि तत्सत्ता जन्यस्य काचित् सत्ता न भवति व्यतिरिक्तत्वात् ततस्तस्यापि न तस्य योग्यता पत्तिः। अतएव सतः असद् यदि जायेत तस्य योग्यता तत्र सतः कारक सतस्य सद्भूतस्य कारणस्य असत् कार्ये योग्यता न भवति, न सिद्ध्यति। एवं ही सा जन्म योग्यतायां व्याप्रियेत यदि तया तस्य जन्मिता युज्येत, यदि जनयिता कर्ता यदि जनयिता कर्ता सहकारिणश्च करणादिरूपा जन्यात्मका स्युः, व्यतिरिक्तैस्तु सद्भिः अपि असतः कथं जन्मिता न कथमपि इत्यस्य इति अस्य आशयः। जन्मकाले घटाभावात् संबंधो नैव कारकैः नासंबंधस्य करणं सत्कार्यात् चेत विद्यते, सन्नपि असौ असंवेद्यः व्यंजकस्याप्यभावतः, तस्मात् स्वयं स्वभावेन भावेर्भावी भवेत् भवः। यह अस्य अर्थ जन्म काले अस्य अन्यत् कार्यकारण भावं निरस्य जन्म काले घटाभावाद संबंधो नैव कारकैः। कारक जन्म काले यदि कारणादिरु सहकार कर्ता सहकारिण करणादिरूपा जन्यात्मका स्युः, व्यतिरिक्तेषु सद्भिः असतः जन्मिता कथं भवेत्। यदि जन्मकाले घटाभावात्, जन्मकाले घटावयन सृष्ट्यादि यदानीं सृष्ट्यादि आकारेण जी घटस्य भावः भवति, तत्सम्बन्धो नैव कारके, कारके चक्र दण्डादिभ्यः सम्बन्धः न भवति। जन्मकाले नास्ति, पश्चात् घटस्य निर्माणं भवति। न जी सम्बद्धस्य करणं सत्कार्यात् चेत् स विद्यते। यदि सत्कार्यात्, सत्कार्यवादिपक्षे सत्कार्यात् असम्बद्धस्य करणं नास्ति, यथा अत्र कारकैः घटादिभ्यः सत्कार्यात् चेत् स विद्यते, सन्नप्यसाव असंवेद्यः। यद्यपि तत्र वर्तते मृत् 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 मिथ्यादिषु मिथ्यादि उपमर्द्यमानासु मृत्तिकालौ तत् सत्कार्यं सह करणस्य सम्बद्धः विद्यते, किन्तु सन्नपि असौ असंवेद्यः व्यञ्जकस्याप्यभावतः, तस्य संवेदनं न भवति, ज्ञानं न भविष्यति। सति अपि व्यञ्जकस्य अपि अभावतः तस्य संवेद्यत्वं न भविष्यति। तस्मात् स्वयं स्वभावेन भावैर्भावी भवेत् भवः। भवः शिवः स्वयं स्वभावेन, देवस्यैष स्वभावोऽयम् आप्तकामस्य का स्पृहा इति उक्त्या स्वभावेन भावैः सद्भावेः विश्वादि आकारेण भवः भावी भवेत्। स्वयं भवः शिवः स्वात्मानं सृष्ट्यादि आकारेण बिभ्रति, सृष्ट्यादि आकारं बिभ्रति। स्वयं भव एव परमेश्वरस्तावत् तथावत् तथाओ अस्थान तथाओ तथा स्थानस्वभावेन नापरेण हेतुना कारणेन भावाभावैः संसारावर्ती फिर भावी भवति अतीक्षणं तत् स्वभावत्वात्।
केनचित् अन्येन हेतुना वा करणेन वा कारकेण केनाप्यन्येन हेतुना कारणेन भावाभावैः संसारवृत्तिर्भवः तस्य भावी भवति, तस्य कर्तृत्वम् अभिन्ननिमित्तोपादान इत्यादिकं परमेश्वरस्य न स्वीकृतम् अत्र। पत्युरसामञ्जस्यात् इत्यस्मिन् तु स्वीकृतम्, भगवतः प्रकृत्या स्वीकृतम्। इतोपि विद्यसत्कार्यं मृत्पिण्डात् किं घटः पृथक् अपृथक् वा पृथक्त्वे तु पटादेः करणं न किम् अनुपादान तैव स्यात् अपृथक्त्वे स एव सः। इतोपि शिवात्मतया अर्थानां सत्कार्यवादोपपत्ति जानीहि, यतो हि मृदपिण्डघटादयः सदा सत्कार्यवादेऽपि कार्यकारणता उपपत्तिः। मृदपिण्डाद्घटस्य पृथक्त्वे तथा च असत्त्वे घटशशविषाणयोरप्यसत्त्वाविशेषात् करणं स्यात्। अत्र मृदपिण्ड पट तन्तु इत्यादौ और शशविषाणादिभ्यः येषं सत्त्वाविशेषात् करणं स्यात् न चास्ति तत्। किन्तु अत्र असत्यर्थे पदसम्बन्धस्य अन्यपरिहारेण कार्यत्वेन स्वीकरणस्य कर्तुमशक्यत्वात् तस्य मृत्पिण्डादेर् अनुपादानता एव स्यात्, प्रकृतिरूपा नैव स्यात् इत्यर्थः। ये स्पष्टम्? जी। मृत्पिण्डादि घटस्य पृथक्त्वे तथा च असत्त्वे अनुपादानता एव स्यात्। पटे शशविषाणादौ शशविषाणयोर् अपि असत्त्वाविशेषात् करणं स्यात्। मृत्पिण्डादिवत् घटादिवत् पटे यत्र पटे किं भवति तन्त्वादि संबंधः भवति और शशविषाणयोर् अत्यन्ताभाव पुरा निरस्तं शशविषाणयोरपि असत्वा विशेषात् करणं स्यात्, तेषामपि करणं स्यात्। न चास्ति तत् यतो हि न भवति असत्यर्थे पदबन्धस्य अन्य अपरिहारेण कार्यत्वेन स्वीकरणस्य कर्तुमशक्यत्वात्। असत्यर्थे पदबन्धस्य अन्य अपरिहारेण कार्यत्वेन स्वीकरणस्य कर्तुमशक्यत्वात्। पदबन्धस्य अन्य अपरिहारेण कार्यत्वेन असत्यर्थे कार्यत्वेन अन्यस्य स्वीकरणं न शक्यते इत्यस्य भावः। तस्य मृत्पिण्डादेर् अनुपादानता एव स्यात्, प्रकृतिरूपता नैव स्यात् इत्यर्थः। तत्र यदि स्वीकरणस्य यदि कार्यत्वेन स्वीकुर्यात् तर्हि मृत्पिण्डादेर् अनुपादानता एव स्यात्, प्रकृतिरूपता नैव स्यात्। अपृथक्त्वे मृत्पिण्ड एव स घटः न तु अपूर्वः। ततः प्रागपि पिण्डो घटः स्यात्। एवं ये अस्य ईदृशी बाधा समायाति यदि असत्यर्थेपि कार्यत्वं स्वीक्रियेत चेत् तर्हि प्रागपि पिण्डो घटः स्यात्। अपृथक्त्वे मृत्पिण्ड एव स घटः न तु अपूर्वः। ततः प्रागपि पिण्डो घटः स्यात्। एवं विधः प्रत्ययः समायान्ति। नाम संस्थान भेदश्चेत् हस्ते मुष्ट्याद्यभेदिता स्थितमेव हि सत्कार्यम् अत एव विनाशिता। नाम संस्थान भेदश्चेत् यदि एवं स्यात् यदि केवलं मृत घटपिण्डयोरेव नामतः एव भेदः वर्तते तो तत् हस्तयोर् निबद्धा मुष्टिः अङ्गुल्यादि संहिता मुष्टिः वर्तते, मुष्टिरपि हस्तमेव और प्रसृताङ्गुलयः हस्तं भवति। एवं नामतः एव भेदः इति चेत् स्थितमेव हि सत्कार्यम् अत एव विनाशिता। अनयापि रीत्या सत्कार्यं स्थित एव, सत्कार्यं तु सर्वथा वर्तित एव। शिवस्य भावनाशेऽपि मौलिनाशेऽपि हेमवत्। शिवस्य यदि शिवः भावनाशे यदि संहारादि दशायाम् इदानीं शिवः न भवति, एवं मौली यथा मौलिनाशेऽपि हेमः तथैव तिष्ठति, एवं भावनाशेऽपि शिवस्तु तिष्ठत्येव इत्यर्थः। एवं मौलिः किं भवति? मौलिः किरीटम्। अच्छा, मौलिनाशे हैमः नाम किरीटं, सुवर्णं। मौलिनाशे भी
हेमवत् हेमस्तु वर्तते तथा तथैव भावनाशेऽपि संसारे असते अपि संहारेऽपि हेमः हेमादिवत् तथैव नाशः कटकरूपेण सद्भावः कुण्डलादिना सुवर्णत्वेऽपि न भ्रंशः संस्थानेऽपि विचार्यताम्। कटकरूपेण सद्भावः हेमस्य कुण्डलादिना कटकरूपेण नाशः मन्येत कुण्डलादिरूपेण सद्भावः मन्येत तो सुवर्णत्वेऽपि न भ्रंशः स्थाने संस्थानेऽपि विचार्यताम्। तो कटकुण्डलादि लौकिक निदर्शनेन संस्थानमात्रभेदः संस्थानेऽपि भेदः विचार्यताम्। तद्विचारेण ये सर्वलोक ये जो पूर्वेण सम्बन्धः किं वर्तते तद्विचारेण शिवाकारणतामेव पर्यवसानयन् तद्विचारेण किं शिवत्वेन तद्व्याप्तम् अव्याप्तं वा विधीयतां व्यापित्वे तद्विनाशित्वम् अव्याप्तौ स्यात् प्रदेशिता। यदि शिवत्वेन तद्व्याप्तं यथा सुवर्णेन कटककुण्डलादीनि व्याप्तानि तद्वत् यदि शिवेन व्याप्तं तो व्यापित्वे तद्विनाशित्वं व्याप्य व्यापक भावे सति व्याप्य नाशे व्यापकः अवशिष्यते। अव्याप्तौ स्यात् प्रदेशिता। यदि न व्याप्तं तो तत्र तावत् मात्र देशे परिचिन्नत्वात् व्याप्तेः तावत् मात्र देशे परिचिन्नं भविष्यति। यत्र न व्याप्तं तावत् व्यतिरेकित्वं स्यात् शिवस्य। ततश्च विभुत्वम् इति संस्थाने उभयथा अविधीयमानो दोषः। व्याप्यत्वभावेऽपि व्याप्यत्वाभावे उभयत्र दोषः समायाति। नैवं यतो हि भावानां विनाशे अस्मासु निष्ठता अंशाभिव्यक्तिता नाशो विनाशः सर्वलोपिता। तो उक्त दोषः अत्र परिहार्यते। नैवं यतो हि भावानां विनाशे अस्मासु निष्ठता भावानां विनाशः अस्माभिः न अभीष्टं। शिवसूत्रे सर्वान्ते वर्तते भूयः स्यात् प्रतिमीलनम्। भूयः स्यात् प्रतिमीलनम्। एक प्रतिविज्ञादर्शने सर्वादो मंगलाचरणे प्रोक्तं सततं पंचकार्य विधायिने। पंचकार्यस्य सातत्यम् एव अस्माकम् अभीष्टम्। तो एवं भावानां विनाशे अस्मासु निष्ठता अंशाभिव्यक्तिता नाशो विनाशः सर्वलोपिता। नाशा विनाशयोरत्र भेदः अनेन विशिंशितम्। नैवं हि भावानां विनाशे अस्मासु निष्ठता। अच्छा, अस्माकं भावानां विनाशः न निष्ठम् इत्यस्य अर्थः। अंशाभिव्यक्तिता नाशः नाशः नाम अंशाभिव्यक्तिता। ये किंचित अंशेन यदि वर्तते अपरेण अंशेन न विद्यते तस्य नाश इति। अत्र अदर्शनम् इति सर्वथा दर्शनं नास्ति। विनाशः सर्वलोपितः। व्याकरणदृशा किं भवति रंसलाई महाभाग? किं सांपदा? नाश विनाशयोः नाश विनाशोति नाशः विनाश सर्वथा नाशो न भवति। तत्र अनस अदर्शने इति विद्यमानस्य वस्तुनः अदर्शनमेव नाशः इति व्याख्या अस्माभिः क्रियते। सर्वथा कस्यचित् पदार्थस्य नाशः न भवति अस्माकं मते। अच्छा, अत्र विनाशः सर्वलोपिता इति लिखितम्। सर्वलोपिता सर्वथा भावेन लोपिता इति। लोपिता अदर्शनम् एकान्ततः दर्शनं विनाशः और अंशाभिव्यक्तिता नाशः। अंशाभिव्यक्तिता कटककुण्डलादीनि सर्वथा नाशः भवति। अदर्शनं भवति। हैमः सुवर्णं तु अवशिष्यते और विनाशः सर्वलोपिता। विनाशे सर्वथा लोपः दध्यादि विकारेषु दध्यादिषु परिणामेषु दुग्धस्य सर्वलोपिता भवति। नष्टे बीजे अंकुरा इत्यादिवत्। न उक्तदोषः यतो भावानां विनाशे विषये निष्ठता अस्मान् प्रति भावा न विनाशो विनाशिनो अस्मान् भिरिष्यन्ते इति यावत्।
अस्मद्दर्शने हि मौलेः उत्पादकाले अंशस्य हेममात्रस्य विभक्तिः प्राक्तनस्य मौलिपरिणामक्षणस्य इति नाश उच्यते, न तु सर्वांशदर्शनम्। अदर्शन तथाभियुक्ते तो व्याकरणदर्शनानुरूपम् एव व्याख्यातम्। हाँ स्वामिपादः एवं एतत् साङ्करमतात् किमपि भिन्नं समानमेव प्रतिभाति वा? ये केवलं स्थूलेक्षिकया तु समानं भवति। अच्छा अच्छा सूक्ष्मेक्षिकया बहु अस्मिन् अस्य प्रकरणं यथा अस्माकं पत्युरसामञ्जस्यात् इति ब्रह्मसूत्रं वर्तते, तत्र ब्रह्मसूत्रे व्याख्यातं ये पाशुपतमतं तत्र प्रकृति एव निमित्तकारणम् उपादानकारणं वा अभिन्ननिमित्तोपादानकारणं वा प्रकृति एव वा साक्षात् शिव एव वा इति पाशुपतमतं निरसितं तत्र मन्ये इमेपि भङ्ग्या प्रत्याचष्टाः सन्ति। किन्तु यथा व्यावहारिकी सत्ता अस्माभिः मन्यते, अस्य द्वितयसचिव परम्परातः शिवस्य एव सर्वात्मभावः, शिवस्यैव विश्वाद्याकारेण आकारेण स्फुरता स्वीक्रियते। सिद्धान्ततः तु नास्ति, प्रक्रियादशायां प्रक्रियादशायां तु वाचस्पतिमतं शुभम् इति उक्तं, तद्वत् प्रक्रियादशायाम् इमेपि सुसङ्गताः इत्येव वक्तव्यम्। अग्रिमां पर्यन्तं षष्टिपर्यन्तं विचारयिष्यामः। पश्चात् पूजनादौ त्वरा भवति किम्? अभिव्यक्तेर्विनाशित्वे तथाप्यनन्त्यमापतेत् इन्द्रियाणाम् असामर्थ्यं मात्रमत्र विनाशिता। अभिव्यक्ति विनाशित्वम् अनेन पुनः परिभाष्यते। अभिव्यक्तेर्विनाशित्वे तथापि आनन्त्यमापतेत्। यदि अभिव्यक्तिः नाम व्यक्तीनां विनाशः स्यात्, विनाशित्वं तर्हि तथापि आनन्त्यम् अभिव्यक्तस्य आनन्त्यं स्यात्। इन्द्रियाणाम् सामर्थ्यमात्रम् अत्र विनाशिता। अत्र येषां मतेपि विनाशिता नाम इन्द्रियग्रहण अयोग्यता। तो येषां मते अदर्शनं नाम अति सूक्ष्म परमाणुवादीनाम् अपि नाश एव मन्तव्यः। यद्वा साङ्ख्ये यन्मन्यते अतिदूरात् इति सामीप्यात्, ये ग्रहणाहेतवः साङ्ख्ये सन्ति। इन्द्रियाणाम् असामर्थ्यं मात्रम् अत्र विनाशिता। असौ एव अनभिव्यक्तिः सप्रच्छन्न तदा स्थितः। अग्रे वक्ष्यति असौ एव अनभिव्यक्तिः। इन्द्रियाणाम् असामर्थ्यं तथा असौ एव अनभिव्यक्तिः सघटादिः शिवतया प्रच्छन्नस्तथा स्थितः। यदामिन् इन्द्रियेभ्यः अग्रहणं भवति, इन्द्रियग्रहणं, तदापि तस्य विनाशः शब्दः सम्यक् न श्रूयते चरण। अच्छा अच्छा, इदानीं श्रूयते किञ्चित्। शिवत्वेन प्रच्छादनं तथा विनाशौ हि नाम उभयेन्द्रियवेद्यत्वाभावः। शिवाभेदः शिवत्वेन प्रच्छादनं तथैव उक्तम्। इन्द्रियाणाम् असामर्थ्यं यत् उक्तं तत्र करणैः अग्रहणम् एव विनाश इति उक्तं। तत् तथा असौ एव अनभिव्यक्तिः। अस्य घटादीनाम् अनभिव्यक्तिः एव तावत् इन्द्रियाणां सामर्थ्यं। तस्मिन् दशायां स घटादिः शिवतया प्रच्छन्नस्तदा स्थितः। इदानीम् अग्रहणं भवति तदानीं तस्यैव विनाशः नाम एकान्तता। तस्मिन् यत् शिवः घटाद्याकारेण शिवः घटः इत्याकारका या स्थितिः भवति, तदानीं तत्र शिवः इदानीं घट इन्द्रियगोचरः नास्ति। तदानीं तत्र शिवः प्रच्छन्नः इति उच्यते। इतोपि नाशो नास्त्यस्य घटस्य करणात् पुनः नाभाव प्राप्तरूपस्य करणं
युज्यते क्वचित् इतोपि अनया रीत्या अनयापि अनेन हेतुना अपि घटादेः पुनः नाशः नास्ति पुनः करणात् न हि यस्य सर्वथा शशविषाणतुल्यम् अभावः किञ्चित् शब्दः श्रूयते। एकनिमेष। जी ये पुराया उक्ति दत्तं यत् घटस्य इन्द्रियेभ्यः अग्रहणे सति प्रच्छन्नः भवति शिवतया प्रच्छन्न स्थितिः भवति तया रीत्यापि घटस्य पुनः करणात् इदानीं करणादिभ्यः ग्रहणं भवति तदानीं पुनः तस्य यथावत् जायते उत्पत्तिः न भवति तस्य प्रतीतिः भवति नाभावप्राप्तरूपस्य करणं युज्यते क्वचित् तस्मात् भावविनाशेऽपि शिवत्वा विनाशिता भावस्य विनाशेऽपि शिवत्वं अविनाशिता भवति इति यावदस्य उदाहरणस्य अस्य युक्तेः अर्थः एवं उत्पत्तिविनाशानि अन्यथा अनुपपत्त्या सर्वशिवता व्यवस्थिता विनाशानि विनाश अन्यथा अनुपपत्त्या अस्मिन् अन्यथा अनुपपत्ति नाम अर्थापत्तिप्रमाणेन अन्यथा अनुपपत्त्याः सर्वशिवता व्यवस्थिता उत्पत्तिः अपि भवति विनाशः अपि भवति शिवस्य सर्वत्वम् अपि न विखण्ड्यते एवं अनेन स्थापितं युक्त्या इतश्च सर्वशिवता अवयवेभ्यो न कुत्र व्यतिरेको अवयविनस्तदेवेदं विचार्यताम् तो अवयवेभ्यः सर्वशिवता इतश्च अनेन हेतोः अवयवेभ्यः अवयविनः व्यतिरेकः न भवति यदि व्यतिरेकः न भवति तर्हि अन्वयः भवितव्यः भिन्नेषु ऐक्यम् अभेदश्च यथा तत्र व्यवस्थितं तथा तत्र परिज्ञेयं पत्युः सामर्थ्यमीदृशम् अभिन्ने भेदता येन भिन्नेष्वप्यस्य भेदता तथा अवयवगं रूपं तथा सर्वपदार्थकम् ये मूलं स्पष्टं भवति किञ्चित् अग्रे अभिन्ने भेदता येन भिन्नेषु अपि अस्ति अभेदता इत्यस्य पत्युः सामर्थ्यं पत्युः पशुपतेः भगवतः ईदृशं सामर्थ्यं भवति यत् अभिन्ने भेदता अहं तेषु न मे ते मयि पश्य मे योगमैश्वरम् इत्यादिव तत्र शिवत्वपेक्षया सर्वशिवत्वपेक्षया अनेन प्रतिपादितं तथा अवयवगं रूपम् अवयविनः अवयवेन व्यतिरेकता न भवति अस्य विचारः भवति वा यथा अवयवगतं रूपम् अवयविनी भासते एवं सर्वपदार्थकं रूपं शिवे भासते इत्यर्थो वा तत् कथं भासते अत्र हेतुः अनेन तत्र परिज्ञेयं पत्युः सामर्थ्यमीदृशम् पत्युः शिवस्य सामर्थ्यम् एव ईदृशं यत् अभिन्ने भेदता भवति येन सामर्थ्येन अभिन्ने भेदता भिन्नेषु अपि अस्ति अभेदता अभिन्ने भेदता भवति और भिन्नेषु अभेदता भवति यथा अवयवगं रूपं तथा सर्वपदार्थकम् अनेन अवयविनः अवयवेन भेदः अत्र हेतुः अवयविनः अवयविना व्यतिरेकाभावः अन्वयाभावः तो अन्वयः व्यतिरेकः स्वभावतः न भवति किन्तु पत्युः सामर्थ्यवशात् भवति पश्य मे योगमैश्वरम् अहं तेषु न ते मयि स्पष्टं तस्य टीका व्याख्या वृत्तिः पठ्यते इतोपि च हेतोः सर्वशिवता अनेन हेतुना अपि अवयवनो व्यतिरेकित्वबाधे सति अपि सर्वशिवस्य सर्वात्मत्वं यावत्तु न व्यभिचरति यथावत् तिष्ठति यथावत् भवति अवयवेभ्यो व्यतिरिक्तो अवयवी न क्वचित् ज्ञाने चाक्षुषे मानसे वा अवभासते द्वितीया अपरा हेतु दीयते अवयवेभ्यः व्यतिरिक्तो अवयवी न क्वचित् ज्ञाने
मानसे चाक्षुषे वा ज्ञाने अवभासते अवभासते यैरपि व्यतिरिक्तौ सौ प्रतिज्ञातः तैः प्रतीतिः समवायवशाद् अभेदेन इष्यते। जी यदि व्यतिरिक्तः अवयविनः अवयवी व्यतिरिक्तः भासते जी तत्र किं समवायसम्बन्धः इति जी गृह्णीयः। इदं एवं च तच्च इदं विचार्यताम् यद्यपि विततावभासे अवयवा भिन्नाः व्यवस्थिताः परमाणुमात्रे यवेदिनी वैतत्याभावात् तथापि एक एव देवदत्तसंज्ञोऽर्धो निस्सम्बन्धि बन्ध एकघनो अवभाति भिन्नेषु एव अवयवेषु ऐक्यं भाति। अत्र विचारः किं वर्तते तत्र अयं प्रयोगः यद्यपि विततावभासे अवयवा भिन्ना व्यवस्थिताः जी तथापि परमाणु मात्रे यवेदिनी वैतत्याभावात् परमाणु अन्यतमः परमाणु भवति यदि परमाणु संघाते एव घटाद्याकारेण आभासते वैतत्याभावात् तथापि एक एव देवदत्त संज्ञा अर्थः संज्ञो अर्थो निसंबन्धिबन्धः एक घनो अवभाति। जी देवदत्त संज्ञः एक घनो अवभाति भिन्नेषु तस्य शिरः देवदत्ताः जी हस्तं देवदत्तं पादौ देवदत्त इति न कस्यापि प्रमा भवति। जी एक घन भिन्नेषु अवयवेषु एक घन अवभाति। जी तत्र यथा ऐक्यं तथा पत्युः शिवस्य चिन्मयस्य सत्सामर्थ्यम् ईश्वर प्रत्यभिज्ञायाम् उक्तम्। येन सामर्थ्येन ये अस्य मध्यमः द्वित्रि अधिकाराः अस्माभिः आङ्ग्लभाषायां नानूदितम्। जी ईश्वर प्रतिविज्ञा अस्माभिः अनूद्य एकैकां कारिकां कृत्वा तत्र गूगल् क्लास् इत्यस्मिन् अपलोड् इति कृतम् अस्माभिः। किन्तु श्रीचरण एकवारं तत् पाठनीयम् एवमेव पाठनीयं यत् केवलं तद् आङ्ग्लमाध्यमेन पठित्वा सम्यक् बोधः न भवति। एकवारं श्रीचरणानां मुखात् शृणुमः सम्यक् बोधः भवेत्। एतदनन्तरं तस्याः पाठो भविष्यति तत्त्वविज्ञायाः पाठो शोभनं। तत्र यथैक्यं तथा पत्युः शिवस्य चिन्मयस्य तत् सामर्थ्यम् ईश्वरप्रतिविज्ञायाम् उक्तं। येन सामर्थ्येन ये पुरापि एकवारं सामर्थ्यं पत्युः सामर्थ्यम् इति उक्तं भगवतः। ये अत्र पत्युरसामञ्जस्यात् तत्रस्मिन् प्रकृतेः पृथक् निमित्तोपादान कारणतः निरस्ता एभ्यः पाशुपतसदृशम् एव मतं। तत् अस्माकं मते एकवारम् ऊहनीयं। भवता क्वचित् ये श्रीकण्ठभाष्यम् अधिगतं श्रीकण्ठभाष्यं ब्रह्मसूत्रस्य योगतन्त्रागम परीक्षायाम् आचार्यपरीक्षायां प्रथमः भागः आसीत्। एतेन व्याख्याता इत्यन्तम् आसीत्। पत्युर असामञ्जस्यात् इति अग्रे भवति। द्वितीये भागे अस्ति किम्? द्वितीयपादे वर्तते। तत् स्वातन्त्र्येण तद् श्रीकण्ठेन किं लिखितम् अस्माकं ब्रह्मसूत्रे किं वर्तते इति विचारणीयं। तदैव अत्र कश्चित् एभ्यः तत्र यथैक्यं तथा पत्युः शिवस्य चिन्मयस्य तत् सामर्थ्यम् ईश्वरप्रतिविज्ञायाम् उक्तं। येन सामर्थ्येन अभिन्ने कि सामर्थ्यं किं स्वतः शिवस्य मन्तव्यः यद्य शिवस्य शक्तिरेव मन्तव्यः यद्वा उभयोः संयोगेन मन्तव्यः तत्र बहु सावशेषः प्रसङ्गः। देवदत्ते अवयवभेदता अवयवेषु च भिन्नेषु एकेव देवदत्तता युज्यते तथा अवयवभेदगतम् एकं रूपम् एवं त्रैलोक्यवर्तिषु अपि सर्वेषु अवयवेषु गतं शिवरूपम् अर्धेषु गतं शिवरूपम् क्वपाणिपादं शिरो यथैकं भिन्नदेशगं तद्वत् सर्वपदार्थानां जगत्यैक्ये स्थितः शिवः। यदा पाणिपादादि अवयवानाम् अवयवी देवदत्तेन पार्थक्यं न भवति एवमेव सर्वपदार्थानां जगति शिवः ऐक्ये स्थितः शिवे सद्वितीयत्वं न भवति इति। अवयवभेदस्यापि अभिन्ना अवयवरूपता शिवरूपता तया एव इति प्रतिपादितम् ईश्वरप्रतिविज्ञायामेव
जगत्यैक्ये शिवरूपतोपपादिका स्थिता शब्दादिर्ग्रहणं नास्ति पूर्वापरसहोदितैः मनसः प्रेरणं कस्मात् प्रागज्ञानेन विना स्थिता सर्वैकता अत एवात्र तथा सौषुप्तबोधनं घटते कथं निमित्तस्य प्राग्योग्या योगचोदितैः योगे जागृदवस्थैव तस्मात् सर्वं शिवात्मकं यत् जगतः सुषुप्त प्रबुद्धन्यायेन अपि जगतः सर्वशिवात्मकत्वं साध्यते एतावता। अद्य भवता पूजादौ विलम्बः भविष्यति विरमामः किम्? महोदय यथा स्वामिनाम् इच्छा आज्ञा। अत्र तु करणीयं श्रीचक्र अस्मिन् समये अद्य पूर्णिमायां अस्माभिः कैलाश मानसरोवरे स्थाल्यां रजत स्थाली इत्यस्मिन् कुङ्कुमेन श्रीचक्रं लिखित्वा तत्र अर्चनं यतोहि तत्र उपस्कराणि न दीयन्ते केचन कानिचित् उपस्करणानि तत्र नीत्वा मानसरोवरस्य तटे अस्माभिः श्रीचक्रं विलिख्य भगवत्या समर्चनं कृतम् अद्य दिने बुद्ध अस्माकं मते किं भवति बुद्धः अस्माकं श्रीचक्रे कथम् एकस्तु गन्धर्वतन्त्ररीत्या षोडशारे बुद्धस्य पूजा भवति गन्धर्वतन्त्रे नित्या गन्धर्वतन्त्रेपि लिखितं विश्वसारीतन्त्रेपि एवं लिखितं प्रथम भूपुररेखात्रये चार्वाक बार्हस्पत्य लोकायतिक एषां दर्शनानाम् अर्चना क्रियते वलयत्रये पुराणी इतिहास स्मार्त दर्शनं समाराध्यते षोडशारे बौद्ध दर्शनम् आराध्यते पश्चात गाणपत्यम और चतुर्दशारे न्याय वैशेषिक सांख्य योग चतुर्नाम समर्चनम दर्शनम नाम एका एव भगवती चित्शक्त्यात्मिका तत्तद्दर्शनस्य प्रतिपाद्य प्रतिपादक अधिष्ठात्री देवतादि आकारेण स्फुरति तत्का सर्वदर्शनस्तयः इति प्रतिविज्ञानसूत्रेषु लिखितम् बहिर्दशारे किं भवति कर्ममीमांसा कर्ममीमांसा यतोहि कर्ममीमांसा अभ्यन्तरे अंतरदशारे ब्रह्ममीमांसा भवति अष्टारे त्रिकोणे शाक्तदर्शनं शाक्तदर्शनमेव सर्वेभ्यः उत्तरार्धिनः महाकाली महालक्ष्मी महासरस्वती महालक्ष्मी इति बुद्ध्या कुर्वन्ति श्री वज्रेश्वरी भगवानिति रीत्या कुर्वन्ति क्वचित् गायत्री सावित्री सरस्वती महात्रिपुर सुंदरी इति रीत्या काश्मीरकेषु केचन कुर्वन्ति अर्चनादिकं ततः परं भवति श्रीविद्या दर्शनचक्रेश्वरी अपि अस्य ये यथा हि अस्माभिः अध्ययनादिविधौ सर्वेपि दर्शनाः दार्शनिकाः असत्कृताः सन्ति चार्वाकमारभ्य ब्रह्मात्मैक्यपर्यन्तं सर्वेषाम् अत्र असत्कारः भवति श्रीचक्रार्चनेन तज्जन्यं क्लेशः तनुः नो चेत् ते यावदायुः येषां कलह एव तावत् स्यात् सुखं न स्यात् अतएव प्राञ्चैः ऋषिभिः महता बुद्धिमत्तया एवं विधा प्रपञ्चितम् क्रियतां भवता नारायण ओम किमस्ति स्वामिपादः भगवान् यदि स्वप्रतिपद अस्ति किं पाठः भविष्यत् न वा आगमिकत्वात् तत्र अनाध्यायाध्ययनादिदोषः अत्र न भवति तर्हि चलिष्यति स्वामिपादः पठिष्यामः विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्पन्नतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जागृतिपाय येष पुरुषो माया परिभ्रामितः
तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। एतावता भगवतः अग्रिमे श्लोके नान्यत् किंचन विद्यते विमृशतां यस्मात् परस्माद् विभोः अस्यैव मन्ये उपब्रह्मणं जातम्। चाओ नारायण।